नमस्कारः। अयि संस्कृतभारती समुपासकाः वार्तावली दर्शकाः, अहं गवीशद्विवेदी वैविध्ययुते अभिनवेस्मिन् चाङ्के भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं ज्योति अपि सर्वान् अभिवादये। अभिवादन प्रिये, अपि जानाति अभिवादन फलं? यथा हि मनुना उक्तम्, अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। जानामि गवीश, परं भवान् अथ च भवन्तः दर्शकाः शान्तेः, सन्तोषस्य, दयायाः, तृष्णायाश्च फलं जानन्ति वा? जानामि, परं सुभाषितरूपेण श्रवणं मत्कृते वार्तावली दर्शकानां च कृते अभीष्टं, तस्मात् फलं ज्ञातुं तावत् मधुरसङ्गीतयुतं शिक्षाप्रदं च सुभाषितमेकम् आस्वादयामः। शान्तितुल्यं तपो नास्ति, न सन्तोषात् परं सुखं, न तृष्णायाः परो व्याधिः, न च धर्मो दयापरः। शांति के समान कोई तप नहीं और ना ही संतोष से श्रेष्ठ कोई सुख, तृष्णा से बढ़कर कोई रोग नहीं और ना ही दया से श्रेष्ठ कोई धर्म। There is no endeavor nobler than peace, no pleasure bigger than contentment, no disease worse than greed, and there is no duty higher than compassion. सन्तोषः परमं सुखं। गवीश, प्राचीनाचार्यैः कियत् सारल्येन ज्ञानराशिरेषः लोकज्ञानाय प्रकटीकृतः। सत्यं वदति, आचार्यैः सनाथीकृता वयं, परं सम्प्रति लोकघटना ज्ञानप्रसारः अस्माभिः विधेयः। तदर्थं शृण्वन्तु तत्र भवन्तो भवत्यश्च द्रुतस्वरेण लोकघटिताः वार्ताः। भारतीयान्तरिक्षानुसन्धान संघटनम् आन्ध्रप्रदेशस्य श्रीहरिकोटास्थलात् 4,100 प्रक्षेपणं विधाय अभूतपूर्व पदक्षेप समन्वितम्। भारतं सम्प्रति जगति प्रथमं राष्ट्रं यद् अन्तरिक्षे युगपदेव 4,100 उपग्रहाणां प्रक्षेपणं विहितवत्। राष्ट्रपतिना प्रधानमन्त्रिणा च अत्रत्याः वैज्ञानिकाः वर्धापिताः। तमिलनाडौ AIADMK अर्थात् अन्ना द्रमुक मुनित्र कडगम इत्यस्य दलस्य नेता ई पलनीसामी मुख्यमन्त्रिपदारूढः। राज्यपालेन श्री विद्यासागर रावेण पलनीसामिना सह 30 संख्याकमन्त्रिणोऽपि पदगोपनीयतायै प्रतिज्ञापिताः। इतः प्राक् पन्नीरसेल्वमस्य मुख्यमन्त्रिपदात् त्यागपत्रं, शशिकलया एतत्पद सम्बद्ध स्वीय दृढारता प्रख्यापनं, न्यायालयद्वारा तस्यै आयाधिक सम्पत्तिप्रकरणे 4 वार्षिकं कारागारदण्डप्रतिश्रावणं च तमिलनाडोः अस्थिर राजनैतिक घटनाक्रम निरूपकाणि। उत्तराखण्ड विधानसभायाः सर्वपदाधृतं निर्वाचनम् अथ च उत्तरप्रदेशस्य विधानसभा निर्वाचनस्य द्वितीय दिवसम् अङ्गीकृत्य मतदानप्रक्रिया शान्तिसमन्विता सम्पन्ना। उत्तराखण्डे प्रायशः 68% मतदानम् अभूत्। जम्मूकाश्मीरस्य बान्दीपुरा हन्दवाड़ा क्षेत्रयोः आतङ्किभिः सह सञ्जाते संघर्षे सेनायाः चतुस्सङ्ख्याकैः वीरसैनिकैः 6 आतङ्कवादिनः व्यापाद्य हुतात्मगतिर्लब्धा। प्रधानमन्त्रिणा नरेन्द्रमोदिना दिल्ल्याः पालम वायुपत्तने हुतिङ्गतेभ्यः सैनिकेभ्यः श्रद्धाञ्जलिरर्पितः। नर्सरी कक्षायां प्रवेशाय विद्यालय सम्बद्धाः दिल्ली प्राशासनिकाः दूरावस्थानादि दिशानिर्देशाः दिल्ल्युच्चन्यायालयेन निरस्तीकृताः। दिल्ली प्रशासनस्य इमे दिशानिर्देशाः मूलभूताधिकाराणां जनहितस्य च विरोधिनः इत्युच्चन्यायालयेन विनिर्दिष्टम्। उच्चतमन्यायालये 5 संख्याकाः न्यायाधीशाः प्रतिज्ञापिताः। साम्प्रतम् अत्र न्यायाधीशानां वर्धिता संख्या 28 केन्द्रीय मंत्रिमण्डलेन स्टेट बैंकस्य 5 संख्याकानाम् अनुदानक्षम बैंकानां भारतीय स्टेट बैंक समवाये विलय स्वीकृतिः प्रदत्ता। मंत्रिमण्डलेन 31 संख्याक लघ्वाकाराणां खनिज पेट्रोलियम भण्डारयुतानां सीमान्त तैलवाति क्षेत्राणां च आवण्टनमपि सहैवाभिस्वीकृतम्। पाकिस्तानस्य सिन्ध प्रान्तस्य सहवानाक्षोपनगरस्थे लालशाहबाज कलन्दर समाधिस्थलीये आत्मघाति विस्फोटे 76 जनाः हताः, 50-200 जनाश्च व्रणिताः। एतदाक्रमणकारणम् ISIS इत्यातङ्किगुल्मः इति तद्वारैव अङ्गीकृतम्। भारत ऑस्ट्रेलिया देशयोर्मध्ये चतुः क्रिकेट निकषस्पर्धा शृङ्खलायाः प्रथमनिकषस्पर्धा आगामि 23 दिनाङ्कतः पुणेनगरे क्रीडिष्यते। अन्याश्च 3 निकषस्पर्धाः बेङ्गलूरु, रांची, धर्मशाला नगरेषु क्रीडिष्यन्ते। यद्यदा चरति श्रेष्ठः तत्तदेवेतरो जनः, स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। भगवद्गीतायाः उक्तिरेषा अद्यापि महत्त्वमावहति। नूनं
स्वकर्मसु मनसा वाचा कर्मणा लग्नानां महाजनानां किं वा गुरूणाम् अनुसरणं तु जगत् करोत्येव। अद्य एतादृशः एव श्रेष्ठजनः मार्गदर्शकः आचार्यः गुरुर्वा तृज्या प्रभागे अतिथिभूतः। संस्कृतं तु संस्कारिणी भाषा। अस्यां च निहितोऽस्ति अपारः ज्ञानसागरः। नानाशास्त्रसंवलितम् एतद् ज्ञानागारं सकलेभ्योऽपि अवगाहनीयं स्यात् इत्येतदर्थम् अपेक्षते संस्कृताध्ययनम्। संस्कृताध्ययनस्य उपादेयतायै विधिविषयम् अवलम्ब्य सर्वोच्चन्यायालये प्रविष्टप्रकरणे येन साफल्यम् अधिगतम् असावस्ति अत्रोपस्थितः छात्रवत्सलः संस्कृतमाधुरी मंडितः डॉक्टर आशुतोष दयाल माथुरः। नमस्कारः डॉक्टर आशुतोष दयाल माथुर महाभाग। मूलतः भवता संस्कृतम् अध्येतं स्नातकोत्तर पाठ्यक्रमं पर्यन्तं, तदनु भवता अकस्मादेव विधिविषयः चितः, किं तत्र कारणं? सत्यं वदामि चेत् वृत्तिराहित्यशङ्कया एव पलायितः आसं पूर्वं परन्तु इदानीं चिन्तयामि यत् संस्कृतज्ञैः अन्येषां शास्त्राणाम् अध्ययनम् अवश्यं करणीयं, विधिविषयस्य अपि सर्वेषामपि विषयाणां। यतः संस्कृतं केवलं भाषा अस्ति, परन्तु भाषायां बहुविधं शास्त्रमस्ति। अतः तत्र व्यवहाररूपेण धर्मशास्त्रे व्यवहाररूपेण विधिविषयस्यैव तत्र सर्वत्र प्रतिपादनमस्ति। सिविल् लॉ, क्रिमिनल् लॉ, एविडेन्स् लॉ, यद्यत् सर्वम् आधुनिके विधिविषये वर्तते तत्तत् सर्वं तत्र वर्तते। अतः तथैव मया चिन्त्यते यत् येपि संस्कृतज्ञाः सन्ति, छात्राः अपि सन्ति, संस्कृतं पठन्ति परन्तु तत्र संस्कृते किमपि शास्त्रमपि पठन्ति। अतः आधुनिकेन शास्त्रेण सह तत्र सम्बन्धं विधाय संयोज्यैव तैः अध्ययनं विधेयम् इति मम मनसि चिन्ता वर्तते। तत्रापि स्मृतौ स्पष्टं लिखितमस्ति मेधातिथेः भाष्ये यत् धर्मस्य विषयः महान् अस्ति, तत्र व्यवहारः विशेषः। व्यवहारे धर्मस्य प्रवेशः नास्ति। व्यवहारः केवलं कानून् अस्ति, लॉ अस्ति, यत्र केवलं राज्ञः एव प्रभावः वर्तते, अन्येषां न इति। तत्र विशेषेण लॉ एव, विधिः एव तत्र प्रतिपाद्यते। अयं विशेषः अस्ति धर्मशास्त्रस्य। अर्थात् संस्कृतज्ञानं विधिविषयाय बहु उपयोगी अवश्यं भवति। इदानीं तु केचन विद्वांसः अत्र कार्यमपि कुर्वाणाः सन्ति। भवतीभिः श्रुतमेव तेषां नाम न्यायमूर्तीनां मार्कण्डेय काटजू महोदयानां। तैः इदं पुस्तकमपि लिखितं यत् मीमांसाशास्त्रस्य प्रयोगः कथम् आधुनिकविधीनां व्याख्यार्थं कर्तुं शक्यते इति। एवम्? आम्, सत्यं। तर्हि अतीव रोचकः अयं विषयः वर्तते। तत्र बहु अनुसन्धानस्य अपि अपेक्षा अस्ति। भारतीयसंस्कृत्यनुसारं, भारतीयसमाजानुसारं किं चिन्तनं तत्र वर्तते इति यदि वयं ज्ञातुम् इच्छामः तर्हि धर्मशास्त्रस्य अध्ययनं, व्यवहारशास्त्रस्य अध्ययनं अतीव अनिवार्यम् अस्ति इति मे मतिः। भवता तु धर्मशास्त्रेपि शोधः कृतः इति शृणोमि। तत्रापि बालाधिकारविषये अथ च दिव्यांगाधिकारविषयेपि भवता अनुसन्धातमस्ति। याः समस्याः इदानीं सन्ति तादृश्यः एव समस्याः पूर्वमपि समाजे आसन्। अतः दिव्यांगानां विषये, तेषां सम्पत्त्यधिकारविषये, बालानां सम्पत्त्यधिकारविषये, स्त्रीणां सम्पत्त्यधिकारविषये तु बहुचिन्तनं तत्र धर्मशास्त्रेषु व्यवहारप्रसङ्गे प्राप्यते एव। कतिचित् कालपूर्वं यदा CBSE इति केन्द्रीयमाध्यमिकशिक्षणपरिषदा शालेयपाठ्यक्रमेभ्यः संस्कृतम् अपसारितमासीत्, तदा न्यायालये विषयोऽयं प्रविष्टः आसीत्। तत्र च भवता महत् कार्यं कृतमस्ति। तद्विषये बहूनां मार्गदर्शनं तत्र सञ्जातं, बहूनां सहयोगः तत्र लब्धः। परन्तु मया एव तत्र अयम् अवकाशः अपि लब्धः। सर्वोच्चन्यायालये याचिका अस्माभिः प्रदत्ता, यदधिकृत्य पूर्वं तु माध्यमिकशिक्षामण्डलस्य सः आदेशः स्थगितः, पुनश्च अन्तिमे निरस्तः एव। न्यायालयेन इदमुक्तं यत् येपि छात्राः संस्कृतं पठितुम् इच्छन्ति
तेषां कृते अवसरः अवकाशः प्रदेयः। संस्कृतम् अनिवार्यं भवति इति तत्र विषयः नास्ति, परन्तु कथमपि कोऽपि संस्कृतं नैव पठितुं शक्नोति इति न स्वीकुर्मः। अयमेव तत्र विषयः न्यायालयस्य। शोभनः तत्र निर्णयः न्यायमूर्तिहंसार्या महोदयेन तत्र प्रदत्तः 94तमे वर्षे गतशताब्दे। तत्र स्पष्टं लिखितं यत् भारतीयसंस्कृतेः संरक्षणार्थं, भारतीयदायस्य संरक्षणार्थं संस्कृतस्य अध्ययनम् अनिवार्यम्। अद्यत्वे यत् शालेयशिक्षणक्रमः अस्ति, पाठ्यक्रमः अस्ति, तत्र संस्कृतस्य कृते किमपि अधिकं करणीयम् इति मतं भवतः? अधिकं न, पूर्वं मम मनसि अयं विचारः वर्तते यत् षष्ठीकक्षातः आरभ्य दशमकक्षापर्यन्तं तृतीयभाषारूपेण यदि येपि संस्कृतं पठितुम् इच्छन्ति तेषां कृते सा व्यवस्था करणीया। इदानीं किं भवति, अष्टमकक्षापर्यन्तं छात्राः पठन्ति, पुनः 2 भाषे ते पठन्ति, तत्र किमपि न्यून्यम् आयाति तेषाम् अध्ययने। अतः दशमकक्षापर्यन्तं यदि संस्कृतस्य अध्ययनं भवति तर्हि शोभनतरं छात्राणां कृतेपि भवेत्, संस्कृत अध्ययनस्य कृतेपि भवेत्। भवान् तु बहुविध क्रियाकलापेषु लग्नः, संस्कृतमपि पाठयति, कथा काव्यादिकमपि करोति। दिल्ली विश्वविद्यालयस्य इतिहासविभागेन सह अस्माकम् अयं सम्बन्धः यत् तत्र येपि छात्राः MA, MPhil, PhD इत्यत्र येपि प्राचीनभारतस्य अध्ययनं कुर्वन्ति ते सेण्ट् स्टीफन्स् महाविद्यालये आगत्य संस्कृतं पठन्ति। तेषां कृते विशिष्टाः पाठाः मया निर्मिताः, कक्षाः प्रचाल्यन्ते, तेषामेव कृते कदाचित् किमपि लिख्यते। एकं तु मया आङ्ग्लभाषया एव गीतं रचितं, यतः केचन छात्राः आगताः ते हिन्दीभाषामपि न जानन्ति स्म, तर्हि तेषां कृते आङ्ग्लशब्देषु संस्कृतविभक्तीनां नियोजनं कृत्वा तेषां कृते गीतं रचितं। चाइल्डः कृष्णः सयति यशोदां, मातः गिव कोका कोलाम्। एवं चलति किमपि छात्राणां रुचिकरं, रुचिसंवर्धनं। बहु शोभनः संवादः अयं। वार्तावलीपक्षतः हार्दान् धन्यवादान् व्याहरामि, उपकृता अस्मि। धन्यवादः। आचार्यप्रवरेण सह संवादमाकर्ण्य प्रशान्ता मन्ये अस्मदीया ज्ञानपिपासा। गवीश, तत्र संस्कृताचार्यः अपि सम्प्रति सरलशिक्षणकक्षायै सिद्धः, शीघ्रमेहि। नमस्कारः। स्वागतम्। अद्य पुनः संस्कृतशिक्षणक्रमे आदौ पुनरभ्यासः। अहं पठामि, मया पठ्यते, अहं लिखामि, मया लिख्यते, अहं खादामि, मया खाद्यते। भवान् अत्र आगच्छतु। एषः विश्वामित्रः, अहं विश्वामित्रेण सह खेलं खेलामि। एषा पाषाणः, एतत् पत्रम्, एषा कर्तरी। अहं वदामि, भवान् दर्शयतु। पाषाणः, कर्तरी, पत्रं, प्रारम्भः, मध्यः, अन्तः। प्रारम्भे किम् आसीत्? पाषाणः। मध्ये किम् आसीत्? पत्रम्। अन्ते किम् आसीत्? कर्तरी। अधुना पुनः वदामि, कर्तरी, पत्रं, कर्तरी, पाषाणः। सम्यक् करोति। प्रारम्भे पाषाणः, मध्ये पत्रम्, अन्ते कर्तरी। गच्छतु। एषा मापिका। मापिकायाः प्रारम्भे एकं, मापिकायाः प्रारम्भे एकं, मापिकायाः अन्ते 12, मापिकायाः अन्ते 12, मापिकायाः मध्ये अत्र 3 चित्राणि। प्रारम्भे रानी लक्ष्मीबाई, प्रारम्भे मध्ये विवेकानंद, अन्ते महाराणा प्रतापस्य चित्रम्, अन्ते महाराणा। दिनस्य प्रारम्भे सूर्योदयः भवति, दिनस्य प्रारम्भे दिनस्य मध्ये मध्याह्नः भवति, दिनस्य मध्ये दिनस्य अन्ते सूर्यास्तः भवति, दिनस्य अन्ते। भवान् अत्र आगच्छतु।
एषः सूर्यप्रकाशः कक्षाया अन्ते वसति, एषः कक्षाया आरम्भे अस्ति, एषः कक्षाया भवती अत्र आगच्छतु। अहं वदामि, अहं पक्षिणां नामानि वदामि, भवती वदिष्यति उड्डीयते। शुकः उड्ड्यते, मयूरः उड्ड्यते, ओ तर्हि शीघ्रं शीघ्रं। शुकः भ्रमरः, ओ तर्हि चिन्तयति, एषा चिन्तयति। मक्षिका उड्ड्यते, सारसः उड्ड्यते, गर्दभः नहीं जानाति, गच्छतु गच्छतु। साम्प्रतम् एकं गीतम्। आरम्भः मध्यः अन्तः इति तिस्रा स्थितयः भवन्ति। आरम्भे दिनस्य भवति पूर्वाह्णः, मध्ये दिनस्य भवति मध्याह्नः, अन्ते दिनस्य भवत्यपराह्णः, प्रातः मध्य सायं दिनस्य इति तिस्रा सन्ध्या भवन्ति। आरम्भे मानवाः शिशवः भवन्ति, मध्ये जीवनस्य युवानः भवन्ति, अन्ते वृद्धा सर्वे भवन्ति। एकवारं शैशवम्, एकवारं यौवनम्, एकवारं यौवनं, वारं वारं नैव मिलन्ति इति तिस्रा स्थितयः भवन्ति। आरम्भः मध्य अन्तः। सम्पन्ना इयं कक्षा। आगामि सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। खेलो वा भाषाभ्यासः वा अतिसरलः मोदकरश्च जायते। अद्य च विशेषरूपेण जन्तुनामानि ज्ञातुम् उत्कण्ठा मे वर्धिता। उत्कण्ठा तु प्रतिस्पर्धिषु अपि वर्तते। केषु प्रतिस्पर्धिषु? गीतानुवाद प्रतिस्पर्धिषु। विस्मृतं वा? अद्य स्पर्धा निर्णयः उद्घोषणीयः। नैव, अहं स्मरामि, परं घोषणापूर्वं शृण्वन्तु स्पर्धागीतम्। मैंने पूछा चांद से कि देखा है कहीं मेरे यार सा हंसी, चांद ने कहा चांदनी की कसम नहीं नहीं। अस्य गीतस्य कृते लब्धाः नैके अनुवादाः, परमेशा प्रतियोगिता, तस्मात् एक एव जेष्यति। अथ च सः विजेता अस्ति वाचस्पतिः मौद्गल्यः। महोदय, भवते शुभकामनाः। पृष्टवानहं विधुं क्वचिद् विलोकिता मत्प्रियेव कामिनी, प्रोक्तवान् विधुः स्वीयरश्मिभिः शपे नहि नहि नहि। पृष्टवानहं विधुं क्वचिद् विलोकिता मत्प्रियेव कामिनी, प्रोक्तवान् विधुः स्वीयरश्मिभिः शपे नहि नहि नहि। पृष्टवानहं विधुम्। तेव गुण्ठनं मयान्वेषितं तावकी न रम्यतान्वेषिता।
दृष्टवांस्तु कलिकाश्च तवोपमां सुमनस्सु च साम्यमन्वेषितम् पृष्ठमुपवनं व्योम्निवाधरातले किं प्रसूनमीदृशं वाटिकावदत् प्रतिकलिकं शपे नहि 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 पृष्टवानहं विधुम् गम्यते नु किंच वीचिवर्तनं कुन्तलाश्च किं नु किं निशाकथा पद्मदर्पणश्च किं तवाधरम् कादम्बरी वास्ति लोचनम् चषकं पृष्ठं व्योम्निवाधरातले मध्यमीदृशं क्वचित् चषकमब्रवीत् मद्यपानतः शपे नहि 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 पृष्टवानहं विधुम् शमितोत्कण्ठा परमोत्कण्ठामेनां पुनः जनयितुं प्रस्तौमः नूतन स्पर्धा गीतम्। ए बाबू ये पब्लिक है पब्लिक, ये जो पब्लिक है ये सब जानती है पब्लिक है, ये जो पब्लिक है ये सब जानती है पब्लिक है। अजी अंदर क्या है अजी बाहर क्या है, अंदर क्या है बाहर क्या है ये सब कुछ पहचानती है पब्लिक है, ये सब जानती है पब्लिक है। भाषाभ्यासिनः संगीतप्रेमिणश्च मित्राणि अस्य गीतस्यापि मनोमोहकं गेयतानुकूलमौलिकानुवादं शीघ्रातिशीघ्रं प्रेषयन्तु। अन्तिमः अवधिः तु अस्ति फेब्रुवरी मासीयः 27 दिवसः। निर्णयश्च तदनु मार्च मासिके 4थे दिने घोषयिष्यते। सन्देशानां माध्यमेन दर्शकानां स्नेहधारा अस्माभिः सततम् आसेव्यते। 6ठ कक्षायाः छात्रा सुगन्धश्रीः लिखति, अहं चिन्मय विद्यालये पठामि, अहं मम विद्यालये संस्कृतभाषां पठामि, अहं वार्तावलीं द्रक्ष्यामि, अहं वार्तावल्याः अधिकतरविषयं जानामि, वार्तावल्यां खेलक्रमे शिक्षणात् संस्कृते अधिकं जानामि। कलमेघा पेरुमलः लिखति यत् वार्तावली कार्यक्रमः उत्तमः, सर्वैः अपि अवगन्तुं शक्यते। एतादृशाः सन्देशाः अस्माकं कृते ऊर्जा स्रोतांसि वर्तन्ते। आयत्यामपि भवतां स्नेहः वार्तावल्यै बहुगुणितो भवतु इति ईशं सम्प्रार्थ्य प्रयामो वयम्। अवसाने च आस्वादयन्तु वर्णमाला गीतम्। नमो नमः। कमलं विकसति सुन्दर सरसि क ख ग घ ङ। कमलं विकसति सुन्दर सरसि क ख ग घ ङ। चटकः गायति चिउ चिउ गीतं च छ ज झ य। चटकः गायति चिउ चिउ गीतं च छ ज झ य। टन् टन् नादं करोति घण्टा ट ठ ड ढ ण। टन् टन् नादं करोति घण्टा ट ठ ड ढ ण। तरुवर शाखा हरिता हरिताः तथ द ध न। तरुवर शाखा हरिता हरिताः तथ द ध न। पश्यत पश्यत लघु लघु मत्स्यान् प फ ब भ म। पश्यत पश्यत लघु लघु मत्स्यान् प फ ब भ म। य
चित्रपतङ्गायारलव यत्र तत्र रे चित्रपतङ्गायारलव शशकशावको धावति कूर्दति शशसः शशकशावको धावति कूर्दति शशसः पठन्तु सर्वे वदन्तु सर्वे कचटतप पठन्तु सर्वे वदन्तु सर्वे कचटतप गख गघम च छ ज झय तठडढण तथदधन पा फा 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 यरलव शशसः पठन्तु सर्वे वदन्तु सर्वे कचटतप कण्ठे